अथ श्रीकाशीविश्वनाथ अष्टोत्तरशतनामस्तोत्रम्। अखिलागमसंस्तुतम् अजादिदेववन्दितम् अखण्डमण्डलाकारम् अनेकजनसेवितम् अनाद्यन्तस्वयंभूतम् आशापाशविमोचकम् आनन्दकाननाधीशं चैवानन्दप्रदायकम् इहलोकस्पृहानेक परिपूरकस्वामिनम् ईशत्वाद्यष्टसिद्धिनम् इन्द्रियग्रामदैवतम् उरगराजभूषणम् उडुराजविभूषितम् ऊर्ध्वलिङ्गम् उमाकान्तम् उरुदुःखविमोचकम् महोज्ज्वलस्वरूपञ्च त्रिपुण्ड्राङ्कितमस्तकम् अन्नपूर्णाविशालाक्षी नाथं गङ्गाधरं विभुम् भावनामात्रसन्तुष्ट हृदयं हृदयेश्वरं भूतभव्यभवन्नाथं भवरोगहरं हरम् महाश्मशानदेवेशं भुक्तिमुक्तिफलप्रदं महोक्षवाहनारूढं मृगहस्तं महेश्वरम् उग्रं भीमं मृडं शर्वं सर्वैश्वर्यप्रदायकं नन्दीश्वरादिसंस्तुतं त्रिनेत्रं ताण्डवेश्वरम् विश्वेश्वं विश्वरूपं च विश्वकारणमव्ययं विषकण्ठं विरूपाक्षं वीरभद्रप्रियं शिवम् महादेवं महेशानं महनीयगुणाकरं श्रीमणिकर्णिकेशं च श्रीमाधवप्रियं प्रभुम् महादेवी समायुक्त शरीरं परमेश्वरं मृत्युञ्जयं मृडानीशं महाभयनिवारकम् भक्तमानसरोवर विहारासक्तशूलिनं भवदुःखविभञ्जकं भक्तवरप्रदायकम् गङ्गास्नपितसर्वाङ्गं बिल्वपत्रादिपूजितं नानालङ्कारसंयुक्तं दिव्यगन्धानुलेपितम् त्रयीवेद्यं त्रिलोकेशं तापत्रयप्रभञ्जकं त्रिपुरसुन्दरीरूपं त्र्यम्बकं